बहुतो सजितमे नमः नमस्ते अद्भुतन्मने बाहुभ्यामुदते नमः शिवतमाशिवसमोवते नमः शिवाजमत्याजातमतजानोर्जमृगया नमस्ते अस्तु भगवन् विष्णे हराय महादेवाय प्रियं हराय त्रिपुराय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वे वराय सदाशिवाय श्रीमन् महादेवाय नमः ॐ नमः सोमाय च रुद्राय च नमः भानुराय दारुणाय च नमः शङ्काय च पशुपतये गणाय च भीमाय च नमो हस्ते पदाय च दोमे पदाय च नमो हस्ते च हरिहरे